ओम श्री गुरुभ्यो नमः हरि ओम शुक्लां भरदरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्न वदनं गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः सरस्वति नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा अथ ध्यानम् पीताम् परङ्करविराजितशङ्खचक्रकौ मोदकी सरसिजङ्करुणा समुद्रम् राधा सहायमतिसुन्दरमन्दहासं वातालये श मनिषम् भावयामि ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं चतुर्विंशतितमं दशकम् प्रह्लादचरितवर्णनम् हिरण्याक्षे बोद्धिप्रभ प्रवरवपुषा देव भवता हते क्रोध क्लपित धृतिरेदस्य स गजः किरण्यप्रारम्भः कशिपुर मरारादिसदसी प्रदिज्ञा प्रदिज्ञा मातेन तव किलवधात्थं स खलु न चिरतः पुरः साक्षात्कुर्वन् सुरनरमृगात्यैरनिधनम् वरल्लब्ध्वा तृप्तो जगति गभवन्नायकमिदम् परीक्षु तन्निन्द्रादगति रदतिवन् त्वामगणयन् निहन्तुन् भूयस्तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्ध्वदितहृदये सूक्ष्मवपुषा न दनुच्चैस्तत्राप्यखिलभुवनान्ते च मृगयन् भिया यातं मत्वा सखलु जित काशीनिवृते ततोऽस्य समजनि सुतो मुणे वीणा पाणे रधिगत भव भक्ति महिमा सवै जातया दैत्य शिशुरपिसुमे समीद्यत्व इरतिं गदस्वद् भक्ताना वरद परमोदा हरणता सुरारीणाम्भास्य तव चरणतास्य स दृष्ट्वा दुष्टात्माश्चिरममुम् गुरुप्रोक्थञ्चासौ विदमिदमभत्राय दृढमिति

पूर्व्योरोषितवा सागरमाधिरस्य त्यभिविदन् वाथोपायानस्मिन् प्यदनुदा भवत्पादशरणे सशुलाय राविधस सुभाहु महासर्पैर्दष्टोऽभ्य नगराहारुतः ग्रीन् गिरीन्द्रावक्षिप्तोऽप्यहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न नि पीडामभजत शङ्काविष्टः स पुनरधितुष्टोऽस्य जनकः कुरुक्त्या तद्येये किल वरुणपाशैस्तमरुणत् कुरोषा स पुनरनुकान् दैत्यदनयान् भवद्भक्तेस्तत्त्वम् परममपि विज्ञानमशिषत् पिता शृण्वालप्रकरमखिलम् त्वत् सुतुति परम् रुशान्तः रूश, प्राहैणम् कुलहत कस्ते बलमिति फलम् मे वैकुण्ठस्तव च जगतरम् चापि सफलम् स एव त्रैलोक्यम् सकलमिति अरे क्वासौ क्वासौ सकल जगदात्मा हरिरिति प्रपिन्धे स्म स्तम्भम् चलितकरवालो तिथि सुतः अतः पश्चात् विष्णो न हि भदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडम मृडय इति श्रीमन्नारायणीये प्रह्लादचरितवर्णनम् नाम चतुर्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः అథ పంచవింశతి పంచవింశతితమం దశకం నరసింహావతారర వర్ణన స్తంభే ఘట్ట్యకశిప కర్ణౌ సమాచూయన్ ఆహూన జగదండకొండ జగ గుహరో ఘోరస్తవా భూత్రవః श्रुत्वा यङ्किल दैत्यराजहृतये पूर्वङ्गदाभ्य श्रुतम् कम्भः कश्चन सम्पपादचलितोऽभ्यम् भोजभूरिष्टरात् दैत्ये दिशु विसृष्टचक्षुषि मगा संरम्भिस्तवतः सम्भूदन्न मृगात्मकन्न मनुजा कारौ वपुस्ते विभो किं किं भीषणमेद तद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फोजत्व विस्फोजत्तवलोग्ररो मिगसत् वर्ष्मा समाजृम्भताः तप्त तप्तस्वर्ण सवर्ण घूर्ण तति रूक्षाक्ष सटाके सर प्रोक्तम प्रणिकुंबिदां परमको जिया तवे तौ अपुहु व्यातौ व्याप्त महादरी सख मुखं फटकोट वल्गन मगा वल्गन्महा जिह्वा निर्गमदृश्यमाणसु तं श्रायुगोट्टामरम् उत्स् उद्स, ह्रस्वस्थवीयस्तरग्रीवम् पीवरदो तु पीवरदोषतोद्गदनक्रूरांसु दूरोल्पणम् व्योमोल्लङ्घिगणाखनोपमखनक्षवान् निर्पितस्पर्ता लुप्र लुप्रकरन्नमामि भवतस्तन्नारसिंहौ वपुः नूनौ विष्णुरयन्निहम्यमु निगम्यमुमितिप्राम्यत्कदा भीषणम् दैत्येन्द्रम् समुपात्र वन्दमधुता धोऽप्याम् पृथुप्याममुम् वीरो निर्गलितोऽथ कक्षपलकौ वृण्हन् विचित्रश्रमान् या वृण्वन् पुनरापपादभुवनग्रासोऽतन् त्वामहो पुनरपि प्रोग्रह्य दोर्भ्याञ्जवा द्वारे थोरु युगेणि पात्यनखरण व्युत्काय स्वक्षो भुवी <coughs> निर्बिंतन नदी गर्भनिर्भर कल रक्ताम्बु भक्तोत्सवं पायं पायमु धैर्ययो बहु जगत संभारी त्यक्त्वा तं हतमाशु रक्तलहरी चित्तो प्रत्युत्पत्य समस्त चाघात्य माने त्वयि भ्राम्यद्भूमि विकम्पिताम्बुधिकुलौ व्यालोलशैलोत्करम् प्रोत्सर्भ चरञ्चरा चरमवो दधौ तावन्मांसवपाकरालवपुषम् घोरान्ध्रमालाधरम् त्वां मध्ये सभमित्थ गुर्वारवम् कोपि भुवने दूरे स्थिता भीरव सर्वे शिमच वासव वा मुख प्रत्येकमस्तोषत भूय्यक्षतरोषाव ब्रह्म ज्ञया बाल के पदयो न मदपे कारुण्य शान्तस्त्वं कर शान्तस्त्वंकरमस्य मूध्नि समदा स्तोत्रैरथो गायतः तस्या कामधियोऽपि ते लोकाय चानुग्रहम् ये वन्नाडित श्रुत्यन्तस्फुटकीत सर्वमगिमन् अद्यतशुद्धा कृते तत्ता तत्ता तत्तादृङ् निखिलोत्तरं पुनरगो कस्त्वाम् परो लङ्घयेत् प्रह्लादप्रिय हे मरुत्पुरपदे सर्वा मया ओ इति श्रीमन्नारायणीये नरसिंहावतारवन्दनं नाम पञ्चविंशतितमं दशकम् समाप्तम् नारायणिलमस्ते नारायणाखिलगुरो भगवन् नमस्ते, भगवन नमस्ते। इति श्रीमद्भागवत सप्तमस्कन्द परिचेतः समाप्तः